रथमारदन्तो हर्षमाणासो दुषितावृत्वा विघ्नेशवायुधा संशिशानाभिप्रयन्तु नरो अग्निरूपा स्वाहा। अग्निर्वमयोजितस्सहस्रेणानिर्नसौरेभूयेति हत्वा यशत्रो निर्भजस्वरेण ओजो मृदोनुदस्वात्मन्योऽभिमाधिमस्मे रुजन् वृणप्रभृणं प्रवेशत्रोणो उग्रं देवायो नन्वारुरुद्रे वसेव सन्निषेकयत्वं स्वाहा। एको बहूनामसि मन्यविदितो विषं विषं युतये संसिषाति अकृतत्वया युजा वयं दिवन्तं घोषं विजयाय कृण्महे स्वाहा। विजेशवदिन्द्रैवानवप्रभो अस्माकं मनयोधिपापवेह प्रियन्ते नाम सौरे वृणीमसि विद्मासमुत्संयुजा बभूत स्वाहा। अभोव्या सहजावज्रसाय कथो विवर्ष विभूत उत्तरं कृत्वा नो मन्यो सामिलोक्ये धनस्य पुरोहोत संसृजि स्वाहा। संसुष्टं जनमुभयोः समागतमस्मभ्यं दत्तां वरुणस्य मन्युः। प्रियं ददानाहृदयेषु शत्रवः पराजितासो अपनिलयन्तां स्वाहा। धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्राः समदो जयेम धनुष्यत्रारवकामं कृणोति धन्वना सर्वा अदिशो जयेम स्वाहा। शान्ता पृथिवी शिवमन्तरिक्षं द्योर्नो देव्यभयङ्गोऽस्तु शिवादिशं प्रदिशं दिशो नापो विश्वतः परिमान्त सर्वतः शान्तिः शान्ति शान्तिः स्वाहा। మధుగారు కత్తెర ఏంటి? కత్తెర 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 పొద్దున ఇచ్చాను కదా. ఏ ఇక్కడే పెట్టాను గూడు కట్ చేసి. తీసేనా తీసే మొత్తం తిప్పే మధ్యలో ఇటు ఎక్కి అటు ఎక్కి. 7 7. పాలు సగం సగం చేసుకోండి, పెరుగు సగం చేసుకోండి. ఆ తర్వాత పెరుగు దాని పక్కన అటు పెట్టే ఇటు పెట్టి మంచిగా.